श्री गुरुभ्यो नमः। भूषणसारः स्फोटनिर्णयः प्रभाव्याख्या। पूर्वतनकक्ष्यायां प्रथमम् एकः वादः प्रस्तुतः। वर्णः नित्यः इति प्रथमम् एकः वादः। तस्य खण्डनं कृतं। वर्णः अनित्यः। तत्र आक्षेपः कीदृशः आगतः इति पृष्टे वर्णेषु वैविध्यं विद्यते तदेव किल। इदानीम् अन्यथा उक्तवान् वा? शब्देषु वैविध्यं विद्यते। तच्च वैविध्यं विविधता कथं सम्भवति इति प्रश्नः। विविधता तावत् उपाधिम् आदाय विविधता भवति। तदानीं तस्य खण्डनं कथं कृतम् इत्युक्ते उपाधिम् आदाय उपाधिनिष्ठः धर्मः उपहिते वस्तुनि व्यवह्रियते, परन्तु उपाधिमादाय उपहिते वस्तुनि नानात्वं न भवति इति खण्डितवान्। उदाहरणं किम्? इदानीं स्फटिकमणिः विद्यते, तत्र जपाकुसुमं विद्यते। जपाकुसुमसन्निधौ स्फटिकमणिः रक्तवर्णः आभासते। तदनन्तरम् अन्यत् पुष्पं नीलोत्पलपुष्पं विद्यते, तस्य सन्निधौ सामीप्ये स्फटिकमणिः नीलवर्णः आभासते। इदानीम् उपाधयः बहवः सन्ति। इत्युक्ते जपाकुसुमम् इति एकः उपाधिः, नीलोत्पलम् इति एकः उपाधिः, सेवन्तिकापुष्पम् इति एकः उपाधिः। उपाधिषु भिन्नेषु भिन्नभिन्नवर्णानां प्रतीतिः उपहिते पुष्पे भवति, परन्तु उपाधयः बहवः सन्ति इति कारणात् स्फटिकमणिः अपि बहुः अस्ति इति भासः न भवति, आभासः न भवति। अतः उपाधिभेदात् उपहिते संख्याभेदः इति न स्वीकर्तुं शक्यते। अन्यदपि उदाहरणं प्रदर्शितं। मुखम् एकं विद्यते, कृपाणे मुखं प्रतिबिम्बते, तद्वत् दर्पणे तद्वत् मणिः सर्वत्र तावत् मुखस्य प्रतिबिम्बनं भवति। यदा दर्पणे प्रतिबिम्बनं तदानीं मुखं दीर्घं प्रतीयते। दर्पणं न, कृपाणे। यदा दर्पणे तदानीम् अन्यथा। यदा नानाच्छेदविशिष्टमणौ तदानीं तावत् अन्यथा तत्र। परन्तु मुखं बहुविधम् इति न भवति किल। पश्यतु, सः किं वदति, नाना उपाधिषु मुखं बहुविधं दृश्यते, बहूनि अपि मुखानि दृश्यन्ते, परन्तु प्रधानमुखे बहुत्वं न भवति। प्रधानमुखम् एकमेव भवति। अवगतं वा? तद्वत् सः वदति। परन्तु अत्र प्रतिपादने शब्ददोषाः सन्ति अथवा त्रुटिः मुद्रणे दोषः अस्ति। तदनन्तरं परिष्कुर्मः। जवासा पिञ्जादिसंयोगात् नीलपीतादिभावेन स्फटिकमणेः कमा इति स्यात्। तत्र कृपाणमणिदर्पणेषु दीर्घादिभावेन भासमानस्य मुखस्य कमा सहस्रदीपाभिव्यक्तस्य घटस्य च तथा। एवञ्च उदाहरणत्रयं दत्तं। नानात्व आदर्शनेन नानात्वं नास्ति, उपाधिकृतभेदः अस्ति, परन्तु उपाधयः अनेके सन्ति इति कारणात् उपहितं मुखमपि अनेकम् इति नास्ति। एवञ्च शब्दे नानात्वं न घटते।
परन्तु शब्दे नानात्वव्यवहारः विद्यते अतः शब्दे विद्यमाननानात्वं वास्तविकमेव। यदि शब्दे नानात्वं वास्तविकं तर्हि शब्दः अनित्यः इत्येव अङ्गीकर्तव्यं। तदेव किल तेषाम् अभिप्रायः, स एव किल। तावत्पर्यन्तं समापितम्। इदानीं मीमांसकाः वेदान्तिनः साङ्ख्याः योगिनश्च ते भिन्नभिन्नसम्प्रदायः। मीमांसकसम्प्रदायः, वेदान्तः वेदान्तिनः अद्वैतवेदान्तिनः, साङ्ख्याः मीमांसकाः इत्युक्ते जैमिनिमहर्षि प्रणीतसूत्राणि मीमांसासूत्राणि। वेदान्तः इत्युक्ते बादरायणकृतसूत्राणि, तत्रापि शङ्करभगवत्पादप्रणीतभाष्यम् आधारीकृत्य तेषामेव विशिष्य वेदान्तित्वेन व्यवहारः। साङ्ख्याः कपिलमहर्षिप्रणीत शास्त्रं। तदनन्तरं योगिनः पातञ्जलयोगसूत्रम् इति तेषां सम्प्रदायाः। ते सर्वेपि मीमांसकाः वेदान्तिनः साङ्ख्याः योगिनश्च किं वदन्ति? शब्दानां नित्यत्वं सङ्गिरन्ते। शब्दाः नित्याः इति ते सङ्गिरन्ते इत्युक्ते वदन्ति। तथा हि गौः इत्यत्र वर्णाः एव शब्दः। गौः इत्यत्र वर्णाः सन्ति, वर्णाः शब्दः। वर्णाः इति बहुवचनं, शब्दः इति एकवचनं। तर्हि गौः इत्यत्र वर्णाः इत्युक्ते तत्र गकारः एकः वर्णः अस्ति, औकारः वर्णः अस्ति, विसर्गः वर्णः अस्ति इति त्रयः वर्णाः। तेषां वर्णानां किं नाम? शब्दः इति नाम। तर्हि अत्र परीक्षा कर्तव्या। वर्णः इति कः उच्यते? शब्दः इति कः उच्यते? वर्णः इति ध्वनिः उच्यते वा, अथवा शब्दः इति ध्वनिः उच्यते वा, अथवा शब्दः इति स्फोटः यथा अस्माभिः अङ्गीक्रियते तद्वत् अन्यत् किञ्चित् अङ्गीक्रियते वा इति परीक्षा कर्तव्या। इदानीं वाक्यम् एवमेव विद्यते। गौः इत्यत्र वर्णाः एव शब्दः। तेषामेव अर्थेन शक्तिरूपः सम्बन्धः। इत्युक्ते वर्णानामेव वर्णाः इत्युक्ते गकारः औकारः विसर्गः इति एतेषां वर्णानामेव अर्थेन साकं सम्बन्धः विद्यते। गौः इत्यत्र त्रयः वर्णाः। गौः इत्यत्र अर्थः कः? सास्नालाङ्गूलादिमान् पदार्थः एव वाच्यः अर्थः। एवञ्च एतेषां त्रयाणां वर्णानाम् एव तेन पदार्थेन सास्नालाङ्गूलादिमत् पदार्थेन सह सम्बन्धः अस्ति। सम्बन्धः, तस्य सम्बन्धस्य किं नाम? शक्तिः इति नाम। शक्तिरूपः सम्बन्धः। तदनन्तरं स्फोटात्मकः शब्दः वर्णत्रयातिरिक्तस्य बुद्धौ अप्रतिभासमानत्वेन तदभावात्। अत्रापि वाक्ये अन्वयक्लेशः मया अनुभूयते। एवं वदामि, स्फोटात्मकः शब्दः नास्ति इति वक्तव्यं। शब्दः नाम कः? स्फोटात्मकः नाम स्फोटरूपः। स्फोटरूपः इत्युक्ते वैयाकरणैः स्फोटः इति यः पदार्थः अङ्गीक्रियते स एव पदार्थः शब्दः इति केचन वदन्ति। परन्तु तत् न इति वक्तव्यं। तत्र किं पङ्क्तिः समीचीना नास्ति। अहं वदामि किं कारणं? वर्णत्रय अतिरिक्तस्य, इदानीं वर्णत्रयं गकारः औकारः विसर्गः, वर्णत्रयमेव शब्दः इति अहं वदामि। इत्युक्ते वर्णः इति यदा वदामि तदानीं तावत् पृथक् पृथक् वदामि। गकारः इति एकः, वर्णः इत्युक्ते केवलं गकारः एव, वर्णः इत्युक्ते अकारः एव, वर्णः इत्युक्ते विसर्गः एव तत्र स्वीक्रियते, व्यवह्रियते। शब्दः इत्युक्ते एतेषां समूहत्वेन कश्चन अङ्गीक्रियते। स च शब्दः स्फोटः एव किल, तदेव किल वैयाकरणाः वदन्ति इत्युक्ते न तन्न। किमर्थं तथा वदसि इति पृष्टे तथा अस्माकम् अनुभवः नास्ति। अस्माकम् अनुभवे स्फोटः इदानीं शब्देन व्यवहरन्ति सर्वेपि लोकाः। लोकस्य पामरस्य स्फोटेन एव मम अर्थबोधः भवति इति एवम् अनुभवः अस्ति वा? अनुभवः नास्ति। वर्णत्रय अतिरिक्तत्वेन स्फोटः इति विद्यते किल।
तस्य बुद्धौ अप्रतिभासमानत्वेन तादृशः स्फोटः बुद्धौ न प्रतिभासते एवञ्च अप्रतिभासमानत्वेन तदभावात् इत्युक्ते स्फोटस्य शब्दत्व अभावात् स्फोटरूपशब्दत्व अभावात् स्फोटभिन्नशब्दः अङ्गीक्रियते परन्तु अत्र अन्वयः तथा नास्ति किल स्फोटात्मकः शब्दः इति किमपि पदं तत्र त्यक्तं विद्यते उनक्कु இருக்கா உனக்கு அப்படி தான் இருக்கா ரெண்டும் ஒரே புக்கு தானா स्फोटात्मकः शब्दः वर्णत्रयातिरिक्तस्य बुद्धौ अप्रतिभासमानत्वेन तदभावात् न चार्थप्रतीतिरूपकार्येण तदवगतिः अन्योन्याश्रयात् सह भवति ननु लोकस्य अनुभवः मास्तु शास्त्रकाराः किं कुर्वन्ति बहुत्र लोकस्य लोके विद्यमानपामरस्य अथवा सामान्यजनस्य यद्यपि अनुभवः नास्ति तथापि कार्यकारणानि आलोच्य एतादृशं किञ्चित् स्यात् इति शास्त्रकाराः अङ्गीकुर्वन्ति किल इदानीं तावत् आपिल् मध्ये विटमिन् ए किम् अस्ति सी विद्यते वा किम् अस्ति क्यारेट् मध्ये विटमिन् सी अस्ति इति वदामः लोकः खादति जनः खादति तत्र विटमिन् सी तावत् किञ्चित् अभिवृद्धं भवति सः न जानाति तथापि तस्य फलं दृष्ट्वा लोकः वदति किल इदानीं तावत् किञ्चित् उत्साहः विद्यते सर् अद्य इति चिकित्सकसमीपे वदति सः अद्य त्वया किं भक्षितम् इति पृच्छति एवञ्च एतदेव तस्य कारणम् इति एवञ्च फलं दृष्ट्वा अथवा इदानीम् उदरवेदना विद्यते इति चिकित्सकसमीपं गच्छति झटिति किं पृच्छति गृहात् बहिः खादितवान् वा इति पृच्छति सर् कथं सर् भवान् जानाति इत्युक्ते एवं लोके फलं दृष्ट्वा अनुमानं भवति तद्वत् सः किं वदति ननु स्फोटः विद्यते इति लोकः न लोकस्य बुद्धौ अवभासः न भवति लोकः न जानाति तथापि फलं दृष्ट्वा स्फोटः विद्यते इति वयं स्वीकर्तुं शक्नुमः किल वदति अर्थप्रतीतिरूपकार्येण शब्दं कश्चन वदति शब्दः इति मास्तु प्रकृते वर्णं वदति प्रकृते एकस्य मुखात् वर्णाः उच्चार्यन्ते गौः ग औः इति वर्णाः उच्चार्यन्ते यः श्रोता विद्यते तस्य पदार्थविषयकज्ञानं भवति इदानीं कारणं किं प्रत्यक्षकारणं किम् अथवा स्फुटकारणं स्पष्टकारणं किं विद्यते इत्युक्ते वर्णानां ध्वनीनाम् उच्चारणं कार्यं किं विद्यते अर्थज्ञानं भवति परन्तु तादृश अर्थज्ञानं कर्तुम् अर्थज्ञानम् उत्पादयितुम् एते वर्णाः न शक्नुवन्ति न प्रभवन्ति किं क्षणिकाः परन्तु तस्य अर्थप्रतीतिः भवति कारणं विना अर्थप्रतीतिः न भवति कार्यनियतपूर्ववर्तित्वं कारणत्वं कारणं कारणं नाम कीदृशं स्यात् कार्यं यस्मिन् क्षणे भवति तस्मात् क्षणात् पूर्वकालपर्यन्तम् अन्ततो गत्वा स्यात् कार्यकालेपि भवितुमर्हति कारणम् इदानीं सत्यं नववादने घटः उत्पद्यते इत्युक्ते मृत् कियत्पर्यन्तं स्यात् एकोननववादनपर्यन्तं मृत् स्यात् मृत्तिका स्यात् ननु नववादने घटः उत्पद्यते सार्ध अष्टवादने मृत् तावत् नष्टा भवति मृत् अस्मिन् लोके कदापि न भवति इत्युक्ते कारणस्य कुत्र कदा विनष्टं कारणं सार्ध अष्टवादने कार्यस्य कदा उत्पद्यते कार्यं नववादने उभयोर्मध्ये सम्बन्धः नास्ति यदि सम्बन्धः नास्ति परस्परं कार्यकारणभावः न भवति इति नियमः अस्माभिः कल्पितः विद्यते तदेव कार्यनियतपूर्ववर्तित्वं कारणत्वम् इति उक्तम् तथैव यागविषये अस्माभिः किम् अङ्गीकृतं मीमांसकैः यागः तावत् इदानीं सः स्वकीय तत्र 20 वयसि 20 वयसि सः यागं करोति यागः समाप्तः
विंशे वयसि अथवा एकविंशे वयसि तावत् यागः समाप्तः। अयं मृतः कदा 80तमे वर्षे तावत् अयं मृतः। तदनन्तरं तस्य किं भवति? स्वर्गः भवति। इदानीं संशयः, स्वर्गस्य कारणं किम् इति? यागः। कः वदति? वेदः वदति। अहं न जानामि। स्वर्गस्य यागस्य च मध्ये सम्बन्धः इति अहं न जानामि। वेदः वदति यागः एव स्वर्गं प्रति कारणं। यदि कार्यम् इष्यते तर्हि यागं कुर्यात्। परन्तु कार्यकारणयोः मध्ये सम्बन्धः स्यात्। तर्हि 80तमे वर्षे यदि अयं स्वर्गं प्राप्नोति तर्हि 80तमवर्षपर्यन्तम् अयं यागः अनुस्यूततया स्यात्। न तथा विद्यते। अनुस्यूततया यागं कर्तुं कोऽपि न प्रभवति। यागः नष्टः। परन्तु याग एव कारणम् इति वेदाः वदन्ति। तर्हि किं वयं कुर्मः? यागः यागात् अपूर्वं किञ्चित् उत्पद्यते। तदेव अपूर्वं किं करोति? स्वर्गं 80तमवयःपर्यन्तं तदेव अनुवर्तते। स्वर्गम् उत्पाद्य तत् अदृष्टं नश्यति। तदेव अदृष्टं किमित्युच्यते? अयमेव अस्य यागस्य एव स्वरूपद्वयं। प्रत्यक्षस्वरूपं क्रिया, यागक्रिया विद्यते किल, प्रत्यक्षस्वरूपम्। अदृष्टं तावत् अदृष्टरूपः यागः। अयमेव यागः अदृष्टत्वम् आपद्य अदृष्टत्वं सत्यम् अदृष्टत्वं प्राप्य फलोत्पत्तिपर्यन्तं तिष्ठति इति एवं वदन्ति। तद्वदेव अत्रापि वर्णाः उच्चरिताः, वर्णाः श्रुताः। इदानीम् 1:09 एव वर्णाः, अथवा तदपि भवतु 1:09 वर्णाः जाताः, नष्टाश्च। 9 ज्ञानं जातं। 9 तावत् वर्णाः न सन्ति। एवञ्च कार्यं दृष्ट्वा स्फोटः अस्माभिः अनुमीयते। अर्थप्रतीतिरूपे कार्येण तदवगतिः इत्युक्ते स्फोटावगतिः इति वदति। न च तथा न वक्तुं शक्यते। किं कारणम्? अन्योन्याश्रयात्। सः वदति, पश्यतु, इदानीं कश्चन पामरः वदति, तर्हि पामरस्य मुखात् गौः इति वर्णाः उत्पद्यन्ते। मया उक्तवत् 1:09 वर्णाः नष्टाः। 9 कम्बुग्रीवा किं तत् सास्नालाङ्गूलादिमत् पदार्थविषयकज्ञानं भवति। तर्हि त्वद्रीत्या कार्यं दृष्ट्वा कारणं त्वया अङ्गीक्रियते। तर्हि कार्यं दृष्ट्वा कारणम् अङ्गीकर्तव्यं। कारणात् कार्यस्य उत्पत्तिः इत्येवम् अन्योन्याश्रयः इति सः वदति। स्फोटः इति कारणं विद्यते इति किम् आदाय वदसि? कार्यमादाय। एवञ्च तर्हि कार्यम् उत्पन्नं स्यात्। कार्यम् उत्पन्ने एव कारणमस्ति इति अङ्गीकर्तव्यं। कारणम् अस्ति इति अङ्गीकर्तव्यं। कारणम् अनुमीयते इति अंशः मास्तु। कारणम् अस्ति इति अङ्गीकारे अनुमानम् इति मास्तु। यतः अनुमितिस्थले तावत् यत् साध्यम् अनुमीयते तदपि त्वया कुत्रचित् दृष्टं स्यात् किल, व्याप्तिग्रहः किल। इदानीं तावत् धूमं दृष्ट्वा यदि वह्निः अनुमीयते तर्हि वह्निः तावत् त्वया धूमेन साकं वह्निः सम्बद्धः, वह्निः व्याप्तः, वह्निः त्वया गृहीतः, ज्ञातः विद्यते। अत्र तावत् कथं विद्यते? कार्यं दृष्ट्वा एव स्फोटरूपस्य कारणस्य सत्ता स्वीकर्तव्या। तत्र अनुमतिस्थले तावत् वह्निः इति एकः पदार्थः विद्यते इति अहं जानामि। परन्तु वह्निपदार्थः पक्षे, पर्वतरूपपक्षे अस्ति इति तदर्थं धूमः मया। धूमं दृष्ट्वा एव वह्निरूपः एकः पदार्थः लोके अस्ति इति तथा न अनुमीयते। अवगतं वा? परन्तु प्रकृते त्वया तथैव किल साधनीयं। किमिति? कार्यं दृष्ट्वा स्फोटः इति एकं वस्तु विद्यते इति अङ्गीकर्तव्यं। स एव स्फोटः कारणमिति अङ्गीकर्तव्यं। तदनन्तरं कारणादेव कार्यविषयकज्ञानं भवति इति अङ्गीकर्तव्यम् इति अन्योन्यः।
किञ्चित् अन्यथा वक्तुं शक्नुमः। पङ्क्तिरीत्या अहं वदामि। अन्योन्याश्रयात् स्फोटरूपकारणसिद्धौ, अवगतं वा? इदानीं ते किं वदेयुः वैयाकरणाः, ननु कार्यं दृष्ट्वा कारणं किञ्चिदस्ति इति अनुमानं भवति, तस्य एव कारणस्य स्फोटः इति नाम दीयते अस्माभिः, तावदेव। इदानीं सामान्यतया कार्यकारणभावः लोके अस्माभिः दृष्टः। किं कार्यम् इति यद्वस्तु विद्यते तस्य कारणेन साकं सम्बन्धः विद्यते। कीदृशसम्बन्धः? कारणे सत्येव कार्यं भवति, तर्हि यत्र यत्र कार्यं तत्र तत्र कारणम् इत्येवं रीत्या व्याप्तिः, यत्र यत्र कारणाभावः तत्र तत्र कार्याभावः इत्येवं रीत्या व्याप्तिज्ञानं भवति। यत्र यत्र अर्थज्ञानं तत्र तत्र स्फोटः, यत्र यत्र स्फोटाभावः तत्र तत्र अर्थज्ञानम् इति एवं रीत्या व्याप्तिः नास्ति। तादृशरीत्या व्याप्तिः नाङ्गीक्रियते अस्माभिः। सामान्यव्याप्तिः कार्यकारणयोः मध्ये, कारणसामान्यस्य कार्यसामान्यस्य च मध्ये यः सम्बन्धः, तादृशसम्बद्धज्ञानमेव अस्माभिः अङ्गीक्रियते। एवञ्च प्रकृतिवैयाकरणः किं वदेयुः? इदानीम् अर्थज्ञानरूपं कार्यं दृष्ट्वा एतादृश अर्थज्ञानरूपं कार्यं प्रति किञ्चित् कारणं स्यात्, यत्किमपि कारणं स्यात्, तच्च कारणं येषु शब्देषु न सम्भवति। किं कारणम्? एतेषु शब्देषु तादृशकारणत्वयोग्यता नास्ति। अतः यत्किञ्चित् कारणम् अस्माभिः अङ्गीक्रियते तच्च कारणं तावत् इतरकारणेभ्यः, इतरकारणानि कानि? घटं प्रति मृत् कारणं विद्यते, पटं प्रति तन्तवः कारणं विद्यते। एतादृश भिन्नभिन्नकारणेभ्यः एतत् कारणं तावत् भिन्नम् इति, तदर्थं वयं किं वदामः? तस्य नाम किं? स्फोटः इति वदामः। एवञ्च कारणसामान्यानुमानं, तत् कारणविशेषानुमानं नास्ति इति वक्तुं, परन्तु अयं किं वदति इत्युक्ते स्फोटसिद्धिः इति वदति। स्फोटसिद्धिः तावत् स्फोटत्वेन रूपेण स्फोटसिद्धिः न, कारणत्वेन रूपेण स्फोटसिद्धिः इति अवगतं वा? सः परन्तु पङ्क्तिः एवं विद्यते, स्फोटरूपकारणसिद्धौ अर्थप्रतीतिरूपकार्यसिद्धिः। अर्थप्रतीतिरूपकार्यसिद्धौ च स्फोट अवगतिः इति अन्योन्याश्रयः। इदानीम् एतादृशशास्त्रस्थलेषु अस्माभिः द्वाभ्यां प्रकाराभ्यां विचारः भवति। एकं कारणं विद्यते किल, तत् कारणम् इति ज्ञाते सत्येव कार्यस्य उत्पत्तिः भवति वा, अथवा तदेव कारणम् इति अज्ञातेपि कार्यं भवति वा? कुत्रचित् कारणे ज्ञाते एव कारणज्ञाने सत्येव कार्यज्ञानं भवति, कुत्रचित् तावत् कारणज्ञानं विनापि इदमेव कारणम् इति ज्ञानं मम नास्ति, तथापि तत् किं करोति? कार्यं करोति। अवगतं वा? कुत्र? इदानीं क्यारेट् एव वदतु, विटमिन् सी अभिवृद्ध्यर्थं तावत् किं? विटमिन् सी कुत्र विद्यते? क्यारेट् मध्ये विद्यते। क्यारेट् खादनेन विटमिन् सी स्यात् इति चिकित्सकाः ते जानन्ति, वैज्ञानिकाः जानन्ति, पामरः न जानाति। क्यारेट् मध्ये विटमिन् सी इति न जानाति, एवञ्च विटमिन् सी तावत् आवश्यकम् इति वदन्ति। सः यदृच्छया बहु क्यारेट् तावत् खादितवान्, ज्ञानं नास्ति। किं ज्ञानं? विटमिन् सी अभिवृद्ध्यर्थं क्यारेट् एव कारणमिति न जानाति, तथापि भक्षिते सति किं कार्यं भवति। परन्तु अर्थविषये भवतु, इदानीं कम्बुग्रीवादिमत् पदार्थविषयकज्ञानं यदि मम अपेक्षते तर्हि कारणज्ञानं स्यात्। अवगतं वा? एवञ्च तत्र तत्र भिद्यते, कुत्र कारणज्ञानं स्यात्? घटः इति शब्दे उच्चारिते एव कम्बुग्रीवादिमत् पदार्थविषयकज्ञानं स्यात्। एवञ्च कार्यं न, कार्यविषयक एवमपि पश्यतु, बहूनि दिनानि तावत् क्यारेट् खादितवान्, परन्तु
विटमिन् सी तस्य शरीरे अभिवृद्धं वा न वा इति न जानाति सः, ज्ञानं नास्ति, तथापि विटमिन् सी स्यात् किल। एवञ्च कारणज्ञानमपि नास्ति, कार्यज्ञानमपि नास्ति, तथापि कार्यं कारणं च अवश्यं स्यात्। अवगतं वा? कुत्रचित् ज्ञानस्य अपेक्षा नास्ति, कुत्रचित् ज्ञाते सत्येव तदुभयं सङ्गच्छेत् इति। एवं सत्यं सत्यं तत्रापि कारणज्ञाने जाते कारणज्ञानानन्तरमेव अयं कार्यपदार्थः इति नास्ति नास्ति तथा नास्ति। ततः कार्यपदार्थं दृष्ट्वा एव अत्र कार्यत्वं वर्तते। यदि कार्यत्वं तर्हि तत्र कारणकर्ता कार्यत्वं वर्तते इति तावत् ज्ञानमेव किल। प्रपञ्चः तावत् कार्यरूपः। शिवज्ञानबोधे तदेव प्रथमम्। अयं प्रपञ्चः कथं विद्यते, पुनः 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 अन्विष्य अस्मिन् प्रपञ्चे बहवः अवयवाः सन्ति। यदि अवयवाः भवेयुः, अयं च प्रपञ्चः कारणरूपः वा कार्यरूपः वा इति विचारः। शास्त्रं किं वदति, शिवज्ञानबोधः, तत् यद् अयं प्रपञ्चः कार्यरूपः एव। कथं वदसि? अत्र अवयवाः सन्ति। लोके यस्मिन् पदार्थे बहवः अवयवाः सन्ति, सः पदार्थः कार्यमेव भवितुमर्हति। कथम्? अवयवाः तावत् झटिति स्वयमेव एकस्मिन् समूहे स्वयमेव अवयवाः न भवेयुः। तत्र तत्र विद्यमानानाम् अवयवानां घटकः कश्चन स्यात्। सेल्फोन् मध्ये बहवः अंशाः सन्ति, स्वयमेव आगताः इति वदामः वा? बैङ्क् मध्ये यत् कार्यं तदपि अत्र अस्ति, टेलिफोन् मध्ये यत् कार्यं तदपि अत्र अस्ति, कैलेण्डर् मध्ये यत् कार्यं तदपि अत्र अस्ति। तर्हि कोऽपि एतत् सर्वं योजितवान् एव। एवञ्च टेलिफोन् इति तावत् बहु अवयवविशिष्टम् इति कारणात् एतत् कार्यं कार्यत्वम् अनुमीयते। कार्यत्वानुमानं कार्यत्वं यदि अनुमीयते तर्हि तस्य कारणं किञ्चित् स्यात् इति तदनन्तरं कारणानुमानं कार्यत्वेन ज्ञाते एव कारणज्ञानं न जातं, परन्तु कार्ये ज्ञाते एव तदनन्तरमेव तद्वत् अत्रापि कर्तुं शक्यते किल। इदानीम् अर्थबोधः भवति, तद् वर्णादेव भवति इति न वक्तुं शक्यते क्षणिकत्वात्। इदानीं कारणं तावत् अनुमीयते, नाम न्याये अस्ति इति कारणस्फोटः इति कश्चन पदार्थः। सः तावत् सिद्धिं प्रति वदति। अत एव पश्यतु शब्दं स्फोटरूपकारणसिद्धौ, स्फोटरूपकारणे ज्ञाते इति न वदति। स्फोटरूपपदार्थसिद्ध्यर्थम् इत्युक्ते किं? पदार्थः कश्चन सिद्ध्येत्। कथं? कार्ये ज्ञाते एव। कार्यसिद्धिः भवति। अहम् एवं वक्तुम् इच्छामि। स्फोटरूपकार्यसिद्धौ इत्यत्र तावत् अस्य ग्रन्थकर्तुः अभिप्रायः तत्र सिद्धिशब्दस्य उत्पत्तिः इत्यर्थः। स्फोटरूपकारण उत्पत्तये अथवा कारणस्वीकारार्थम् अर्थप्रतीतिरूप कार्यसिद्धिः, अर्थप्रतीतिः एव तत्र कार्यं विद्यते। अर्थज्ञानं विद्यते किल। अर्थज्ञानमेव तत्र कार्यं विद्यते। तादृशकार्यं सिद्ध्येत् उभयत्र तथा एव। अर्थप्रतीतिरूपकार्यसिद्धौ, अर्थप्रतीतिरूपकार्यं यदि सिद्ध्येत् तर्हि स्फोट अवगतिः, स्फोटः इति एकः अस्ति इति ज्ञाते एव अर्थविषयकज्ञानं भवितुमर्हति। अवगतम्? अथवा किं भवति, वक्तुः एवम् अभिप्रायः, अस्याः पङ्क्तेः अयम् अभिप्रायः। कश्चन पामरः विद्यते, गकार गौः इति वदति। सोपि किं जानाति? सोपि जानाति इति अङ्गीकर्तव्यं। सोपि किं जानाति? अयं गकारः क्षणिकः, औकारः क्षणिकः, विसर्गः क्षणिकः। अयं तावत् 1:09 गौः इति उक्तवान्। ते शब्दाः नष्टाः। तर्हि यदि नष्टाः, अस्माकं सर्वे वदन्ति किल, நான் உங்களுக்கு அதான் சார் காத்துட்டுருக்கேன், நீங்கள் வரலன்னு ஒன்றா பண்ணுறேன். ஒரு வேலையை சொல்லிட்டு போனால் பண்ணி வைக்கணும்ல, யாராக இருந்தாலும் பண்ண மாட்டேன்றாங்க. என்ன, அதான் உங்களுக்காக தான் சார் காத்துட்டுருந்தேன்
நான் இல்லைன்னு இல்லை, நீங்கள் இல்லாமல் காரணம் இல்லாட்டினா காரியம் நடக்கக்கூடாதான் அவனுக்கு சாஸ்திரம் வாசிச்சதுனால. तथा अयं किं कुर्यात्, इदानीं कारणं नास्ति इति कृत्वा तस्य पामरस्य अर्थप्रतीतिरूपकार्यसिद्धिः न भवति. सः तूष्णीमेव तिष्ठेत्. गौः इति उक्तं, परन्तु मम तावत् अर्थज्ञानं न जातं, न भवेत्, न जातमपि इल्ल, न भवेत्. किं कारणं? कारणं नास्ति. किं कारणम् इत्युक्ते यत् श्रूयमानत्वेन कारणत्वेन यत् विद्यते तत्तावत् आशु विनाशि विद्यते. एवञ्च यदि मम अर्थप्रतीतिरूपकार्यं स्यात् तर्हि कारणं किञ्चित् स्यात्. तर्हि कारणं किं स्यात्? स्फोटः इति एकं कारणत्वेन अङ्गीक्रियताम्. इदानीम् आम् कारणमस्ति, स्फोटरूपं कारणमस्ति इति कृत्वा अर्थप्रतीतिः मम भवितुमर्हति. तर्हि प्रकृते कथमस्ति? स्फोटरूपकारणसिद्धौ एव अर्थप्रतीतिरूपकार्यसिद्धिः इति स्यात्. भवतु स्फोटरूपकारणस्य सिद्धिः कथं भवति? अर्थप्रतीतिः यदि भवति, कार्यं यदि भवति, तदानीमेव कः संशयः स्यात्? यदि कार्यं जातं परन्तु कार्यं तावत् कार्यत्वेन तस्य ज्ञानं न भवति. पश्यतु, 9 अस्य कम्बुग्रीवादि सास्नालाङ्गूलादिमत् पदार्थविषयकज्ञानं जातं. ज्ञाने जाते संशयः भवति. इदं ज्ञानं तावत् कीदृशं? कार्यरूपं वा इदं ज्ञानं, कारणरूपं वा इदं ज्ञानम्, अथवा अन्यत् यत्किञ्चित् वा? अवगतं वा? ज्ञानं जातं, எனக்கு தெரிஞ்சு போச்சு. ஆனால் இது இந்த ஞானம் எனக்கு எங்கிருந்து வந்தது? இயற்கையாகவே இருக்கக்கூடிய ஞானமா, இல்லை ஏதோ ஒரு சப்தத்தை சொன்னதுக்கப்புறம் அதனுடைய காரியமாக வந்திருக்கக்கூடிய ஞானமா, இல்லை வேற ஏதாதா அப்படின்னு ஞானம் பவதி. தச்ச ஞானம் कार्यरूपम् इति चेत् तस्मिन् ज्ञाने कार्यत्वं यदि सिद्ध्येत् तर्हि कारणं किञ्चित् स्यात्. कारणं प्रकृते किं सिद्धं विद्यते? शब्दाः एव सिद्धा, वर्णाः एव सिद्धाः सन्ति. वर्णाः नष्टाः. समीपे कः अस्ति? घटः तावत् नष्टः. समीपे तावत् कश्चन अस्ति. तर्हि घटं सः तावत् कः घटं छेदितवान् इति पृष्टे समीपे यः विद्यते स एव इति प्रथमं संशयः भवति. तदनन्तरं सः तावत् दूरे विद्यते, सः पङ्गुः विद्यते. तर्हि तदनन्तरं किं? सः पङ्गुः विद्यते, सः एतत् ताडयितुं छेदयितुं न शक्नोति किल इति. तदनन्तरं तर्हि अन्यः कश्चन मध्ये आगतः स्यात्. यदि अन्यस्य सिद्धिं विना अन्यः कोऽपि अत्र आगतः इति तस्य स्वीकारं विना किं न सिद्ध्यति? घटस्य भङ्गः न सिद्ध्येत्, परन्तु घटः भग्नः. तेन अन्यः कश्चन आगतः इति अङ्गीकर्तव्यं. किमपि तद्वत् प्रकृते यत् ज्ञानं जातं 9 तच्च ज्ञानं कार्यम् इति अङ्गीकृत्य तादृशज्ञाननिष्ठकार्यत्वं प्रति कारणत्वं शब्देषु न भवति इति निश्चित्य तदनन्तरं मध्ये अन्यः कश्चन कारणत्वेन स्वीकर्तव्यः. तत् किं? तत्र कारण अनुमानं. कार्यत्वं दृष्ट्वा कार्यत्वेन कारण अनुमानं. तर्हि तत्र ज्ञाने जाते एव कारण अनुमानं भवति, कारणे सिद्धे एव कार्यज्ञानं भवति. इत्युक्ते अर्थप्रतीतिरूपकार्यसिद्धिः भवति इति अन्योन्याश्रयः इति वदति. स्फोटरूपकारणसिद्धौ अर्थप्रतीतिरूपकार्यसिद्धिः, अर्थप्रतीतिरूपकार्यसिद्धौ च स्फोटावगतिः इति अन्योन्याश्रयः. अवगतं? वर्णनित्यतावादिनां तु गकारौकारविसर्जनीयाः एव गोशब्दाः. इदानीं ये वर्णाः नित्याः तेषां मते किम् इति वदतु. इत्युक्ते वर्णाः सन्ति किल, ते एव शब्दः, तेषां समुदायः एव शब्दः इत्युच्यते.
वर्णनित्यतावादिनां तु गकार उकार विसर्जनीयाः एव गोशब्दाः। इदानीं पश्यतु, गोशब्दाः इति बहुवचनं प्रयुक्तवान्। ते च श्रोत्रग्राह्याः, एवञ्च गोशब्दाः एव श्रोत्रग्राह्याः। तर्हि वर्णाः इति किञ्चित् निर्दिशति, शब्दाः इति किञ्चित् निर्दिशति। अयं शब्दः श्रोत्रग्राह्यः इत्यपि निर्दिशति। अत एव लोके श्रोत्रग्राह्ये वस्तुनि शब्दप्रयोगः। सः किं वदति, लोकव्यवहारमेव प्रमाणत्वेन दर्शयति। लोकं पश्यतु, गौः इति वदति, गौः इति वदति। इदानीं गकारः औकारः विसर्गः इति एते एव श्रोत्रेण ग्राह्याः भवन्ति वा न वा? गौः इत्युक्ते गकारः औकारः विसर्गः इति एते एव श्रोत्रेण ग्राह्याः भवन्ति। ये श्रोत्र, तर्हि ते के वर्णाः? तेषु एव वर्णेषु शब्दः इति व्यवहारः विद्यते। एवञ्च लोकव्यवहारः अत एव इत्युक्ते, अत एव इत्यनन्तरं यदुच्यते तदेव हेतुः सर्वत्र। एवञ्च लोकव्यवहारमेव हेतुत्वेन आश्रित्य, कः लोकव्यवहारः? इदानीम् उक्तं किल, श्रोत्रग्राह्ये वस्तुनि, श्रोत्रग्राह्यं यत् वस्तु विद्यते तत्र शब्दप्रयोगः, एवं लोकव्यवहारः। एवञ्च शब्दः नाम वर्णव्यतिरिक्तः कश्चन स्फोटरूपः नास्ति। परन्तु शब्दः इति यः विद्यते सः नित्यः इत्यपि अङ्गीकरोति। तत् कथम् इति सः स्वयं वदति। वर्णः वा, वर्णः इति यः उच्यते सः वर्णः वा भवतु शब्दः वा भवतु, इदानीं नित्यत्वेन कश्चन अङ्गीकर्तव्यः। सत्यं, नित्यत्वेन शब्दः इति यः सः नित्यः इति वक्तव्यं वा, वर्णः इति यः अङ्गीक्रियते सः नित्यः इति वक्तव्यं वा? यदि शब्दः नित्यः तर्हि तस्य स्वरूपं किं, ध्वनिः एव वा? यदि वर्णः नित्यः तर्हि सः किं रूपः, ध्वनिरूपः वा इति तत् अङ्गीकर्तव्यं। ते च वर्णाः परमाणुवति निरवयवाः इति वदति। वर्णाः सन्ति किल, इदानीं वर्णाः इति ये गकारः, गकारः नाम कः? ग, स एव गकारः। औकारः नाम कः? औ, औकारः इति शब्दः औ इति वाच्यः। औकारः इति वर्ड्, औ इति तावत् मीनिङ्ग्, अवगतं वा? तद्वत् विसर्गः इति शब्दः, ह इति तावत् अर्थः। इदानीं तावत्, इदानीं गकारः इति वदामः तर्हि ग विद्यते किल, तत्र अवान्तर अवयवाः सन्ति वा इति प्रश्नः। सन्ति इति वैयाकरणाः वदन्ति। पश्यतु, आङ्ग्लभाषायां किं वदन्ति, वैयाकरणाः एवं गच्छन्ति, सर्वस्यापि निरवयवः कोऽपि पदार्थः नास्ति। इदानीं क्रियाविषये अस्माभिः दृष्टं किल, सावयवत्वमेव, तत्र अधिश्रयणम् इति वदामः। अधिश्रयणम् एकः, तत्रापि अवान्तरव्यापारः भवितुम् अर्हन्ति। तत्र यदि कालः सेकेण्ड्, मैक्रो सेकेण्ड्, मैक्रो सेकेण्ड्, नानो सेकेण्ड् इति तावत्, ततोपि यदि कालस्य भेदनं भवति तावत्पर्यन्तं सर्वत्रापि पदार्थे अवयवाः सम्भवन्त्येव। परमाणुः इति अस्माभिः एकः पदार्थः अङ्गीक्रियते, परमाणुभेदने कृते तत्रापि अवयवाः सम्भवन्ति। अस्माभिः नाङ्गीक्रियते तावदेव, इत्युक्ते गौरवात्, अनवस्थाप्रसङ्गात्, अनवस्था भवति इति कृत्वा परमाणुपर्यन्तमेव वयं स्थित्वा ऊर्ध्वं वयं सर्वव्यवहारं कुर्मः. परन्तु परमाणु அணுவையும் துளைத்தெல்லாம் வருதுடா, தமிழ்லாம் வருதுடா. திருக்குறளோட பற்றி சொல்லும்போது அணுவையும் துளைத்து இருந்தால் அது அதில் 7 கடலை அடக்கினதாக திருக்குறள் அப்படின்னு வரும். तद्वत् वैयाकरणाः किं वदन्ति, एकम् उदाहरणम् इदानीं नाहम् एकं वदामि. आङ्ग्लभाषायाम् इज़ट् इति वदन्ति. इज़ट् इति एकः वर्णः, तेषां शास्त्रे एकः वर्णः. परन्तु
भाषान्तरे झट् इति लिखतु इति वदतु, सः इस् आ ट इति 3 वर्णान् लिखति सः। आङ्ग्लभाषायाम् एकः वर्णः, झट् इति तावत् 3 वर्णाः। तद्वत् ग इति वदामः। ग इत्यत्रापि एव इति एतेषां ध्वनीनां योजनेन ग इति उत्पद्यते इति वक्तुं शक्नोति कश्चन। अवगच्छति वा? एवं एकैकस्मिन् अपि ध्वनिरूपे वर्णे अवयवाः बहवः सम्भवन्ति। अस्माभिः न अवगन्तुं शक्यते। यदि कोऽपि पदार्थः भवतु, यदि टैनी इति वदन्ति किल, अनुद्भूतं यदि स्यात् तर्हि अस्माकं दृष्टिगोचरः न भवति। उद्भूतः स्यात् तदानीमेव रूपं वा भवतु, शब्दः वा भवतु। इदानीमपि शब्दाः अत्र सन्ति किल, कथं ज्ञायते? यदि बहवः शब्दाः सन्ति, फ्रीक्वेन्सी इति वदन्ति किल, अत्र यः ध्वनिः विद्यते तादृश फ्रीक्वेन्सी गृहीतुं यदि मम निकटे यन्त्रं स्यात् तर्हि तत् यन्त्रं किं करोति? तं ध्वनिं स्वीकृत्य मम तावत् प्रदर्शयति। पुलिस् जनाः एतदेव किल कुर्वन्ति, सर्वत्र किं किं फ्रीक्वेन्सी विद्यते इति दृष्ट्वा अन्यः यदि कोऽपि वार्तालापं करोति तर्हि कीदृशवार्तालापः इति जानाति सः। अस्माभिः तावत् तत्र घण्टाध्वनिः श्रूयते, किं स एव ध्वनिः उद्भूतः विद्यते। अन्ये ध्वनयः न श्रूयन्ते, अनुभूताः। एवमेव लोके सर्वं। तर्हि ग इत्यत्रापि अवान्तर अवयवाः भवेयुः। अतः एकः वर्णेषु अवयवा तत्र पदे नवर्णा विद्यन्ते, अन्यः सः अन्येन अन्यया दृष्ट्या तथा उच्यते। इदानीं सर्वत्र अवयवाः सम्भवन्ति इति, परन्तु अयं किं वदति तथा नास्ति। ग इत्युक्ते तत्र गत्वम् इति एकः धर्मः। एवञ्च तत्र अवयवाः न सन्ति इति तथा एव अङ्गीकर्तव्यम् इति एते शास्त्रकाराः, मीमांसकाः, वेदान्तिनः, तत्र यौगिकाः, तद्वत् साङ्ख्याः। ते च वर्णाः परमाणुवत् निरवयवाः इति। तत्र परमाणुविषये यथा अवयवः सम्भवन्ति इति मया तावत् ग्रन्थम् अतिरिच्य उक्तं मया। परमाणुषु अपि अवयवाः सम्भवन्ति इति मया परमाणुपर्यन्तम् अस्माभिः स्त्रीयते। परमाणुभेदे कृते एव स्फोटः भवति किल, அதனடா பண்றா, பரமாணுவை தொலைக்கிறது தானே பாம்ன்றது ஏதோ சொல்கிறா, 2 பரமாணு சேர்க்கறது உடைக்கிறது இதெல்லாம். ஆனால் வந்து பரமாணுவத்தை நிரவயவாக சந்தி வர்ணாः एते च एकत्वविशिष्टाः एव। तर्हि किं पश्यतु, लोके ग इति गकारः एकः एव, अवगतं वा? ग सर्वत्र लोके, भूलोकः वा भवतु, स्वर्गलोकः वा भवतु, वैकुण्ठं वा भवतु, कैलासं कुत्रापि सर्वत्र ग इति गकारः एकः एव, सर्वत्र अ इति अकारः एकः एव। तत्र अवयवाः न सन्ति, अत्वम् इति एकः धर्मः। एते च एकत्वविशिष्टाः एव वर्णाः, अवगतम्? एकत्वविशिष्टाः इत्युक्ते इदानीम् अत्र आ इति अयम् अहं वदामि, तस्मिन् प्रकोष्ठे अन्यः आ इति वदति, अयम् अकारः तावत् अन्यः, सः अकारः अन्यः इति नास्ति, एकः एव अकारः। इदं वदामि सर्, उपरि गच्छतु, तदानीं सः एव वदति। एकत्वविशिष्टा एव जाति, विशिष्टाः एव एते वर्णाः। यथा एक एव आकारः, इकारः, उकारश्च इत्येवं रूपेण, तर्हि एक एव सर्वत्र लोके एक एव आकारः, एक एव आकारः, एक एव इत्येवं रूपेण वक्तव्यम्। अवर्णादेः एकत्वे तत्र अत्वकत्वादि जातयोपि न सन्त्येव। तर्हि पश्यतु, अवर्णे किमस्ति? आत्वं विद्यते। आवर्णे आकारे किमस्ति? आत्वं विद्यते। इकारे किम् अस्ति? इत्वं विद्यते इति लोकव्यवहारः अस्ति किल। तत् साधु वा इति पृच्छति। अत्वम् इति अङ्गीकर्तव्यं, परन्तु अत्वं जातिः इति न अङ्गीकर्तव्यम्। इत्युक्ते जातिः जातिः इति एकम् अङ्गीकुर्वन्ति शास्त्रकाराः। जातिः इत्युक्ते किमर्थं जातिः इति एकम् अङ्गीकर्तव्यम् इति पृष्टे वदन्ति,
यदा नाना पदार्थाः सन्ति, नाना व्यक्तयः सन्ति, कुत्र तत्र 10 घटाः सन्ति, कश्चन शिशुः आगच्छति, वस्तुतः पृथक् पृथक् आब्जेक्ट् विद्यते। प्रथमघटः अन्यः, द्वितीयः अन्यः, तृतीयः अन्यः, अन्यः अन्यः, सर्वोपि भिन्नः एव, सर्वस्यापि भिन्नभिन्नदेशः अस्ति। एकः घटः अस्मिन् स्थाने निक्षिप्तः, अन्यः अस्मिन् स्थाने, अन्यः अस्मिन् स्थाने, भिन्नभिन्नः निक्षिप्तः। अन्यदपि स्वीकरोतु, एकः तावत् कृष्णवर्णः, एकः रक्तवर्णः, एकः पीतवर्णः, एवं भिन्नभिन्नवर्णाः। एकः महान् घटः, एकः तावत् मीडियम्, एकः स्वल्पः, एवमस्ति। शिशुः आगच्छति, आगत्य किं वदति, ओ सर्वं समानमेव वा, एल्लामे ओन्नुदानान् केक्कुरान्। किमर्थं सः पृच्छति? सर्वस्यापि पदार्थस्य देशः भिन्नः, वर्णः भिन्नः, परिमाणं भिन्नं विद्यते, उपादानमपि भिन्नं विद्यते। प्रथमं तावत् मृद्घटः, अन्यः रजतघटः, अन्यः स्वर्णघटः, अन्यः कांस्यघटः, अन्यः पित्तलघटः। शिशुः किं पृच्छति, ओ सर्वं समानमेव वा? सर्वं समानम् इति ज्ञानं तस्य शिशोः कथं जातम् इति पृष्टे सर्वत्र घटत्वं घटत्वं घटत्वम् इति एकां जातिं सः अङ्गीकरोति। व्यक्तिद्वारा तस्य चक्षुः तावत् व्यक्तिमेव पश्यति, व्यक्तिद्वारा जातिं गृह्णाति। यदि प्रथमं घटं पश्यति, एवञ्च तस्यां व्यक्तौ एवं एवं यदि स्यात् तर्हि तदेव घटत्वम् इति स्वमनसि केनचित् रूपेण तदेव घटत्वम् इति, एवं घटत्व इति शब्दादिकं सः न जानाति। घटत्वम् इति एतदेव जातिः इत्यपि न जानाति। ज्ञानं विनापि कुत्रचित् अनुभवः भवति। एतद् प्रथमघटे कीदृश अनुभवः तस्य विद्यते, स एव जात्यनुभवः। तत् समानजातिं द्वितीयव्यक्तौ पश्यति। तृतीयव्यक् 10 घटेषु दृष्ट्वा ओ सर्वेपि समानाः एव वा? तदनन्तरं किं पृच्छति, एतेषां सर्वेषां किं नाम इति पृच्छति। एते सर्वेपि घटाः इति वदति। तर्हि तावत् सर्वोऽपि पदार्थः घटरूपः एव, सर्वत्र घटत्वम् इति विद्यते इति तदनन्तरं शास्त्रादीनि पठित्वा स्वीकरोति। तर्हि किं स्वीकरोति? व्यक्तिः इत्युक्ते सः भिन्नः पदार्थः। जातिः नाम का, किमर्थम् अङ्गीकर्तव्या इत्युक्ते यः कश्चन धर्मः समानेषु अनेकेषु पदार्थेषु विद्यते, यः कश्चन धर्मः अनेकेषु समानेषु बहुषु पदार्थेषु विद्यते, स एव धर्मः जातिः इति अङ्गीकर्तव्यः। किमर्थं? तदानीम् अङ्गीकारे कृते एव जातिपदार्थे अङ्गीकृते एव लोकव्यवहारः कथं सङ्गच्छते। न केवलम् अयं घटः, अयमपि घटः, सोऽपि घटः इति व्यवहारः भवति, इति ज्ञानं भवति। ज्ञाने सिद्धे एव घटमानय इत्युक्ते यं कमपि घटम् आनेतुं सः प्रभवति। एतत् बहु कार्यम्। एवञ्च जातिः इति पदार्थः अङ्गीकर्तव्यः। स च किमर्थः इत्युक्ते यदा नानाव्यक्तयः सन्ति तदानीम् एकां व्यक्तिम् आधारीकृत्य इतरव्यक्तीनां ज्ञानार्थम् अन्यदपि वदन्ति, वयं वदामः। प्रथमदिने तावत् पिता शिशुम् उपदिशति। गृहद्वारे कश्चन पशुः आगच्छति, पशुं निर्दिश्य अयं गौः इति निर्दिशति। इदानीं तस्मिन् दिने सा गौः रक्तवर्णा अस्ति, तस्य शृङ्गद्वयं विद्यते, वालः विद्यते, एवञ्च सर्वं विद्यते, शुद्धः विद्यते सः गौः। द्वितीयदिने तावत् अन्यः कश्चन पशुः आगच्छति। शिशुः स्वयमेव वदति, ताता ताता अयं गौः इति वदति। कथं? पितुः संशयः, मया प्रथमदिने तावत् तत्र रक्तवर्णपशुं दृष्ट्वा निर्दिश्य एव गौः इति निर्दिष्टम्। इदानीं कृष्णवर्णः अस्ति अयं पशुः, तस्य तावत् शृङ्गद्वयमासीत्, अस्य तावत् सार्ध एकशृङ्गमेव विद्यते।
तस्य दीर्घबालः अतः तावत् बालः तावत् ह्रस्वः विद्यते कथं वा शिशुः गृहीतवान् इत्युक्ते प्रथमदिने व्यक्तिद्वारा गोत्वजातिं स्वीकृतवान् तदेव सा एव गोत्वजातिः अथवा तत्समानगोत्वजातिः द्वितीयदिन पशो विद्यते इति कारणात् तादृशजातिविशिष्टा इयमपि व्यक्तिः गौः एव एवञ्च एतदर्थं जातिः अङ्गीकर्तव्या तर्हि नैयायिकाः किं वदन्ति यत्र एक एव पदार्थः तत्र जातिः मास्तु इति वदन्ति अवगतं वा तर्हि अत्रापि अकारः इति यदि एकः एव तर्हि अत्वजातिः इति न अङ्गीकरोतु तर्हि एते वदन्ति आम् अत्वं विद्यते अत्वं जातित्वेन नास्ति पश्यतु अत्वम् इति एकम् अङ्गीकर्तव्यम् इति वदन्ति अवगतं वा अत्वं तावत् धर्मत्वेन अङ्गीकर्तव्यं जातित्वेन न इत्युक्ते एकः एव पशुः विद्यते अतः एकः एव परमेश्वरः विद्यते ईश्वरः सः प्रथमदिने तावत् काश्यां सः आविर्भूतः प्रप्रथमम् ईश्वरं दृष्टवान् द्वितीयदिने तावत् तत्र अन्यत्र कुत्रापि केदारनाथ वा केदारनाथे तावत् ईश्वरं दृष्टवान् स एव परमेश्वरः इति स एव इत्युक्ते तर्हि काश्यां यं परमेश्वरं दृष्टवान् तस्मिन् परमेश्वरे या जातिः ईश्वरत्वजातिः परमेश्वरत्वजातिः सा एव जातिः अस्यामपि व्यक्तो विद्यते इति कृत्वा यदि परमेश्वरत्वं जातित्वेन अङ्गीक्रियते तर्हि किं भवति परमेश्वरद्वयम् इति स्यात् अतः परमेश्वरत्वम् इति धर्मः अस्तु परन्तु सः धर्मः जातित्वेन नाङ्गीकरोतु तद्वत् अत्वं विद्यते किल अत्वम् आत्वम् इति एतत् सर्वं तावत् अत्वम् इति अस्तु परन्तु जातित्वेन अङ्गीकारः मास्तु इति एते अङ्गीकुर्वन्ति सर्वेपि अवर्णादेः एकत्वे तत्र अत्वकत्वादिजातयोपि न सन्त्येव अवगतम् अत एव सोऽयं गकारः इति एकत्वप्रत्यभिज्ञापि सङ्गच्छते इदानीं कारणं द्वयं वदति सोऽयं सर्वेषामपि एकम् उदाहरणं विद्यते लोके सर्वेषामपि शास्त्रकाराणाम् एकमेकम् उदाहरणं विद्यते स्वकीयशास्त्रसिद्धान्तस्थापनाय सः वदति पश्यतु सोऽयं गकारः इति एवं प्रत्यभिज्ञाव्यवहारः लोके विद्यते वा அதே ககாரண்டா அப்படின்றான் இப்போ सोऽयं गकारः इति प्रत्यभिज्ञा कदा भवति प्रत्यभिज्ञा ரீகால் எப்போ வரும்னா பொருள் ஒன்றா இருந்தால் தான் ரீகாலே வரும் வேறு வேறு பொருளாக இருந்தால் ரீகால் வராது அப்போ सोऽयं गकारः इति प्रत्यभिज्ञा अस्ति इति कारणात् किम् अङ्गीकर्तव्यं गत्वम् इति एकः धर्मः अङ्गीकर्तव्यः व्यक्तिः एका एव इति अङ्गीकर्तव्यं यदि सः गकारः अन्यः यदि अयं गकारः अन्यः तर्हि सोऽयम् इति व्यवहारः न भवति इति कन्नडः अवा सोल्लुवा ईस्या सत्यम् अयं प्रत्यभिज्ञा तावत् वास्तविकप्रत्यभिज्ञा नास्ति सोऽयम् इत्युक्ते तस्मिन् गकारे यः धर्मः तत्सदृश या जातिः तादृशजात्यवच्छिन्ना व्यक्त्यन्तरं नाम एवञ्च जातिः समाना विद्यते इति कारणात् प्रतिभिज्ञा व्यक्त्येकत्वम् आश्रित्य प्रतिभिज्ञा नास्ति अत्रापि व्यक्त्यन्तरे विद्यते इति कारणात् सोऽयम् इति எப்படின்னு இவன் வியாக்கியானம் பண்ணுவான் புரியுதா எல்லாம் சாஸ்திரக்காரெல்லாம் அங்கங்கே பண்ணுறது இதுதான் ஆனால் எது இப்படி பண்ணிட்டு இருக்கும்போது ஏதாவது ஒரு சாஸ்திரக்காரர்களுக்கு பலமாக மாட்டிடும் இவனும் ஒரு திருஷ்டாந்தம் சொல்லுவான் அவனும் ஒரு திருஷ்டாந்தம் சொல்லுவான் ஒரு சாஸ்திரக்காரனுக்கு அந்த இடத்துல திடமாக வந்துடும் அப்படி வரலன்னா எங்கள் கிரந்தக்காரர் அப்படி தான் சொல்லிருக்காருன்னு போட்டு முடிச்சிடுவான் அங்கே அதான் விஷயம் अतएव सोऽयं गकारः इति व्यक्त्येकत्वप्रत्यभिज्ञापि सङ्गच्छते ननु अर्थात् वेरे विषयं यदि अकारः एकः औकारः एकः तर्हि ह्रस्वाकारः दीर्घाकारः प्लुताकारः अनुनासिकाकारः निरनुनासिकाकारः उदात्ताकारः अनुदात्ताकारः एवं 18 भेदाः नैव भवन्ति किल அப்படின்னு கேள்வி கேட்பான் இதுக்கு என்ன பதில் சொல்ல போகிறான் உபாதி பேதாத் அத்திர பேதாகம் சொல்லுவான் உபாதி யார்
धर्मः कुतः इत्युक्ते एक एव இந்த பक्षம் முடிஞ்சிட்டு वर्णः एकः एव अत्वम् इति तावत् धर्मः एव जातिः नास्ति मुञ्जुपोचु भेदाः कथमिति अनन्तरं पश्यामः श्रीगुरुदेवः